ईश्वरीं सर्वभूतानां काम्यो भवेन्द्रियं गन्धाद्यार्चनम् अक्षतं समर्पयामि नमः नैवेद्यं पुष्पमालादिकं समर्पयामि नमः वस्त्रं समर्पयामि नमः चन्द्रसेन हविषा देवाल्मदन्वद प्रसन्तोषासीदा शङ्क्रीत्मै नमः शरदविनि सदास्यासन् परिधयत्रि सतसमिलः कृताः देवादर्पन्वारा अवदनं गुरुकं वसुम्मा सजनेन जज्रमय जन्तदेवास्तानि धर्माणि प्रथमान्यासन्न देहनाकं महिमानः सचन्दजन पूर्वे साध्याः सन्ति देवाः सकास्यासन् परिधयत्रि सतसमिलः कृताः कितना लाइट है इसका टेक्निक?